अथ श्रीमाहेश्वरतन्त्रे षोडशम् पटलम् पार्वत्युवाच देवेश भगवान् शम्भो यत्त्वयोक्तमलौकिकम् तच्छ्रुत्वा हृदयम् मेद्य मज्जते विस्मयो दधौ तत्रोक्तम् यत्त्वया देव प्रिया भगवतस्तुयाः कामशेषानुभूत्यर्थ मिहासन्निति शंकर अवशिष्टः कथं कामोऽनुभूतस्ताभिरीश्वर कथं वा लक्षये युस्ता लक्षणैरिति तद्वद मर्त्यलोकगतानां च कृष्णस्त्रीणां महेश्वर गुरुभावं गतोऽसि त्वम् प्रोक्तवानसि यद्रहः योगिनो ज्ञानिनो भक्ताः कर्मनिष्ठास्तपोधनाः तेषाम् गुरुस्त्वमाद्यो हि तत्तत्तत्त्वोपदेशकः त्वामनादृत्य ये पापा प्रवर्तन्ते स्वकर्मसु न तेषाम् जायते सिद्धिः कल्पकोटिशतैरपि त्वमेव सर्वधर्माणाम् कर्ता वक्ताभिरक्षिता त्वद्भक्त्यैव हि संसिद्धिर्नृणाम् भवति कर्मजा त्वदुक्त्या बोधमाप्स्यन्ति भूतले भगवत्प्रियाः मर्त्यदेहगतानाम् तु गुरुभूतोऽसि शङ्कर तस्मादवश्यमेवैतद् उपदेष्टव्यमीश्वर मय्यपि कृपया नूनम् रहस्यमिदमद्भुतम् शिव उवाच धन्यासि देवदेवेशि ललितम् ते परम् वचः श्रुत्वा प्रसन्नहृदयः कथयिष्ये कथाम् शुभाम् अहम् लोकगुरुः साक्षात् धर्मवक्ता जगत्त्रये तम् माम् निन्दन्ति ये मूढास्तेषाम् सिद्धिः कथम् भवेत् नानादैवतसद्भक्त्या नानाधर्मैर्व्यवस्थिताः तत्र तत्रोपदेष्टाहम् तम् माम् निन्दन्ति पामराः किं न कुर्वन्ति ते मूढाः यतो मायामहेषितुः बलीयसी विमोहार्हान् विमोहयति नापरान् भविता फलरूपश्च येषाम् धर्मः सनातनः तेन निन्दन्ति देवांश्च धर्मान् वेदान् मतानि च पाखण्डवादनिरता वेदधर्मविनिन्दकाः नरकम् प्रतिपद्यन्ते न निवर्तन्ति कर्हिचित् इदमेव लक्षणम् देवि मर्त्यलोकगतासु तत् अक्षरः परमात्मा च स्वभिन्नौ पुरुषा बुभौ शब्दब्रह्म परब्रह्म ह्येतदप्यद्वयम् प्रिये शब्दब्रह्मोदिता धर्माः कर्मज्ञानादयः प्रिये ते सर्वे स्वात्मबोधाय यदि कामविवर्जिताः धर्मानुष्ठातृनिन्दाभिर्धर्मा एव विनिन्दिताः तत्र धर्मस्य निन्दाभिः शब्दब्रह्मैव निन्दितम् तन्निन्दया परब्रह्म अक्षरः स्याद्विगर्हितम् गर्हिते ह्यक्षरे देवि गर्हितः पुरुषोत्तमः स्वभर्तुर्निन्दया देवि तत्प्रियाणाम् कुतो गतिः न निन्देन्मनसा वाचा धर्मान् वेदपथान् शिवान्
ब्राह्मणान् कर्मनिष्ठांश्च हविः कामदुघाश्च गाः। तस्मादित्यादिकं सर्वं मनसा वेद्य तत्त्वतः निन्दाद्वेषादिरहितो भजते पुरुषोत्तमम्। प्रतिविन्द्याद्देवदेवेशि कृष्णस्यैव प्रियेति ताम् सर्वमक्षरसम्भूतम् विदित्वानन्यभावतः। प्रणमेन्मनसा वाचा तमाहुः कृष्णवल्लभा पातिव्रत्यमिदं देवि तदनन्यविभावनम्। सो एवेदं बभूवाग्रे पश्चादप्येवमेव सः को एवान्योऽस्ति देवेशि तत्त्वदृष्ट्यावलोकने। तस्मादिदं पातिव्रत्यं कृष्णस्त्रीणां मयोदितं पातिव्रत्यपरिज्ञानं यो न जानाति केवलम्। न तस्मिन् वासनालेशो निश्चितं सुरबन्दिते पतिव्रता धर्ममिमं सद्गुरोः शास्त्रतोऽपि वा। निशम्याप्नोति तन्निष्ठां तमाहुः कृष्णवल्लभा केचिद्वदन्ति वै मूढाः पातिव्रत्यमितोऽन्यथा। एक एव पतिः सेव्यो नान्यो मान्यः कदाचन अन्यस्य सेवया लोके योषित् सा पतिता भवेत्। पातिव्रत्यमिदं देवि लौकिकं न त्वलौकिकम् अनीश्वरः परिच्छिन्नः सदोषो लौकिकः पतिः। योषित् सापि तथा लोके पातिव्रत्यमतस्तथा ईश्वरस्तु विभुः साक्षाद् विश्वात्मा विश्वविग्रहः। स एव सर्वरूपैश्च नामभिः ख्यातिमागतः सर्वनामस्वरूपं च ज्ञात्वा ब्रह्मसनातनम्। दृष्ट्या विषमया देवि सर्वत्र परिपश्यति पातिव्रत्यमिदं भद्रे मयैतत् कथितं शुभम्। इत्येतन्निर्णया ज्ञानाद् बिभ्रमन्ति विमोहिताः षड्दर्शनानि मेऽङ्गानि पादौ कुक्षीकरौ शिरः। तेषु भेद तु यः कुर्यान् मदङ्गच्छेदको हि सः। एवं पतिव्रता धर्मं सम्यग् ज्ञात्वा गुरोर्मुखात् पतिं परिचरेद्यस्तु तमाहुः कृष्णवल्लभा। श्रुत्वा कृष्णकथालापं यद्वपुः पुलकाङ्कितम् आनन्दाश्रुजलं नेत्रे तमाहुः कृष्णवल्लभा। श्रीपार्वत्युवाच कामसङ्कल्परहितं कर्मवर्णाश्रमोचितं कस्मात् करोति यस्येच्छा कामसङ्कल्पवर्जिता। अनुद्दिश्य फलं देव न बालोऽपि प्रवर्तते ब्रह्मसृष्टिगतो जीवः कस्माद्व्यर्थं प्रवर्तते। मोहसृष्टिसमुद्भूताः स्वर्गादिफलमोहिताः ते कर्मणि प्रवर्तन्ते न तच्चित्र महेश्वर। कृष्णप्रियाः कृष्णरूपा वासनाभिः समागताः कथं ताः कर्मणि व्यर्थे नियोजयसि शङ्कर। शिव उवाच अप्रबुद्धः प्रबुद्धो वा कर्म कुर्यात् सदा हितं सकामं निन्दितं कर्म मुमुक्षुं प्रतिमानिनि। क्रियावान् पुरुषः श्रेष्ठो भवाब्धिं तरते सुखम्
क्रिया विरहिता लोके धर्म भ्रष्टा विभान्ति मे। अश्रद्धानाद्धर्मेषु विद्वांसः कृपया विभो नोपदेश्यन्ति शास्त्रार्थ मुशरे बीजवत्प्रिये। न च तत्त्वस्य निर्धारः शास्त्रहीनस्य जायते तदर्थं निर्णयं शास्त्रं त्यक्त्वान्यत् साधनं मुधा। स्वपुच्छालम्बनं यद्वत्तितीर्षोः सागरं यथा विना तत्त्वस्य निर्धारं शङ्कापि न निवर्तते। शङ्कापङ्काङ्कमलिने हृदये नैव सुन्दरी प्रेमार्कप्रतिबिम्बः स्याद् येन कृष्णः प्रभासते। तस्माद् वर्णाश्रमाचारभ्रष्टे नरचतुष्पदे नैव ज्ञानं तथा भक्तिर् यथार्थो देति निश्चयः। नित्यं नैमित्तिकं तस्मात् कर्तव्यं तदशङ्कया। काम्यं निषिद्धं यत्कर्म तत्तु दूरात् परित्यजेत्। नित्यं नैमित्तिकं कर्म फलं बध्नाति न क्वचित् अननुष्ठानमात्रेण प्रत्यवायस्तु जायते। अनुष्ठाने फलं नास्ति चित्तशुद्धिं विनेतरत् काम्यादिकर्मकर्तारो देहभाजः पुनः पुनः। तस्मात् काम्यं परित्यज्य नित्यं विद्वांसमाचरेत् अप्रबुद्धदशायां च प्रबुद्धायामपि प्रिये। कर्तव्यं सहजं कर्म न तान् विघ्नः प्रभूयते। प्रबुद्धस्यापि यत्कर्म तत्र मे निर्णयं शृणु। वार्तामात्रेण विज्ञानं प्रबोधो नैव वास्तवः। साक्षात् प्रबोधे देवेशि देहः सद्यो विलीयते। तस्माच्छाब्दप्रबोधोऽयं परमार्थो न विद्यते। संसारमोहनाशाय शाब्दबोधो न हि क्षमः। न निवर्ते ततिमिरं कदाचिद्दीपवार्तया। ज्वलितः पतितो देहो यदा विरहबह्निना तदा विद्यादात्मबोधमन्यथा शाब्द एव सः। शाब्दप्रबोधमात्रेण नित्यं नैमित्तिकं त्यजेत्। प्रत्यवायी स विज्ञेयो नासौ बोधमवाप्नुयात्। यावद्देहाभिमानस्यान् ममता तावदेव हि। तावद्देहानुबन्धित्वात् कर्म कर्तव्यमेव हि। शास्त्रोक्तं कर्म कर्तव्यं विकर्मं विनिवृत्तये। विकर्मणि प्रवृत्तिस्तु नृणां स्वाभाविकीयतः। विकर्मणः प्रभावेन देहभाजः पुनः पुनः। नित्यं नैमित्तिकं देवि फलं सङ्कल्पवर्जितं। चित्तं शोधयते साध्वि न तु देहाय जायते। का हानिस्तत्र देवेशि निष्कामाचरणे नृणाम्। इत्येवं निर्णया ज्ञानान्मूढाः पण्डितमानिनः। त्यजन्तः शोधनं कर्म पापचित्ता भ्रमन्ति वै। सांसारिकसुखासक्तं ब्रह्मज्ञोऽस्मीति वादिनम्। कर्म ब्रह्मोभयभ्रष्टं तं त्यजेदन्त्यजं यथा। देहेन्द्रियसुखासक्तो ब्रह्मज्ञोऽस्मीति यो वदेत्। न तं वैज्ञानिनं मन्ये मणिभूषितगर्धवम्।
ब्रह्मवादं पुरस्कृत्य वर्णाश्रम निबन्धनाः विलुम्बन्तः क्रियाः सर्वाः लोकनाशकरा हि ते ब्रह्मवादः कलियुगे गेहे गेहे जने जने भविष्यति ततः काले धर्मकर्म विलोपनम् धर्मकर्म विहीनानाम् पापमेवानुसेवताम् तेषाम् आसुरजीवानाम् नरकम् न निवर्तते तस्मादेवं सुनिर्णीय धर्मकर्मपरायणाः कृष्णमेवानुसेवन्तस्तान् मन्ये कृष्णवल्लभाः इति ते कथितं देवि वासनालक्षणं मया यज्ञात्वा इह चिरादेव स्वात्मबोधः प्रजायते इति श्रीपाञ्चरात्रे श्रीमाहेश्वरतन्त्रे शिवपार्वतीसंवादे षोडशं पटलम्।